श्रीमश्चङ्कराचार्यविरचितं शिवमानसपूजास्तोत्रं रत्नैः कल्पितमानसं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोधाङ्कितं चन्दनं जाजी चम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यताम् सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्ष्यं पञ्चविधं पयोदधियुतं रम्भाफलं पानकं शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलं ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रं चामरयोर्युगं व्यजनकं चादर्श्यकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिबहुविधा हेतः समस्तं मया सङ्कल्पेन समर्पितं तव विभो पूजां प्रभो। आत्मत्वं गिरिजा मतिः सहचरा प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरोः यद्यत्कर्म करोमि दत्तदखिलं शम्भो तवाराधनम् करचरणकृतं वा कर्मवाक्कायजं वा श्रवणनयनजं वा मानसं वापराधं विहितमवहितं वा सर्वमेतत्क्षमस्व शिवशिवकर्णाब्धे श्रीमहादेवशिम्भो